श्री विष्णु सहस्त्रनाम स्तोत्रम ज्ञानवृक्ष टीवी में आज आप सुनेंगे श्री विष्णु सहस्त्रनाम। हरि ओम। ओम विश्वं विष्णुवष्टकारो भूतभव्य भवत्प्रभुः भूतकृत उद्भूत भृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रौ क्षेत्राक्षरः एव च योगो योगविदामनेता प्रधानपुरुषेश्वरः नारसिंहवपुश्रीमानः केशवः पुरुषोत्तमः सर्वशिवः स्थाणुर्भूतादिर्निधिर्व्यः संभवौ भावनौ भर्ता प्रभवः प्रभुरीश्वरः शम्भुः शम्भुरादित्यः पुष्कारक्षौ महास्वनः अनादिनिधनौ धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभौ अमरप्रभुः विश्वकर्मा मनुत्वष्टा स्थाविष्टः स्थविरो ध्रुवः अग्राह्ये शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रीककुब्धामः पवित्रं मङ्गलं परम् ईशान प्राणदः पाणौ ज्येष्ठः श्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भौ माधवौ मधुसूदनः ईश्वरौ विक्रमैधन्वै मेधावी विक्रमः क्रमः अनुत्तमौ दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्वः विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्यः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धि सर्वादिरच्युतः वृषाकपर्येभे आत्मा सर्वयोगी विनिश्रितः वसुर्वसुमनः सत्यः समात्मा असमितः समः अमोघः पुण्डिराक्षौ वृषकर्मा वृषाकृतिः रुद्रौ बहुशिरा बभ्रू विश्वयोनि शुचिश्रवः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वज्ञः सर्वविद्वान् अनुर्विश्वसक्षेणो जनार्दनः वेदौ वेदविद्व्यङ्गौ वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्षौ धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यः चतुर्दृष्टः चतुर्भुजः भ्राजिर्षु भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघौ विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रौ वामनः प्रांशुरमोघः शुचिरर्जितः अतीन्द्रः संग्रह सर्गौ धृतात्मा नियमो यमः वैद्यो वेद्य सदा योगी वीरः माधवौ मधुः अतीन्द्रियो महामायो महोत्सायो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुश्रीमान् मेयात्मा महादृदृकः महेश्वासो महिर्भर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दौ गोविन्दौ गोविन्दाम्पतिः मरीचिर्मनोमहंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृत्यु सर्वदिक्सिंहः सन्धाता सन्धिमानस्त्रः अजौ दुर्मशनः शास्ता विश्रुआत्मा सुरारिः गुरुर्गुरोत्तमौ धामः सत्यसत्यपराक्रमः अनिमिषः स्रगवी वाचस्पतिरुदार्दधि अग्रणी ग्रामणी श्रीमाणः न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपातः आवर्तनौ निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तकौ वहनी अनिलौ धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग् विश्वभूभिगः सत्कर्ता सत्कतः साधुर्जः नुर्नारायणो नरः असंख्यौ अप्रेमात्मा विशिष्टः शिष्टकृच्छुः सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धसाधनः वृषा हि वृषभो विष्णुर्विश्वपर्वा वृषोदरः वर्धनौ वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजौ दुर्धरौ वाग्मयी महेन्द्रो वसुदौ वसुः नेकरूपो वृदरूपः क्षिपिविष्टः प्रकाशनः ओजस्तेत ओदितुदित्रः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टक्षरो मन्त्रो चन्द्रांशु सुभास्कर द्युतिः अमृतांशो शुद्भवो भानु शशिबिन्दु सुरेश्वरः औषधं जगतः सेतु सत्यधर्मप्रकारमः भूतभव्यभवनाथः पवनः पावनौ अनलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः आदिकृतयुगावर्तौ नेकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित् अनन्तजितः इष्टौ अविशिष्टशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राणः प्राणदो वासवानुजः अपामनिधिरधिष्ठानं प्रमत्तप्रतिष्ठितः स्कन्धौ स्कन्धरौ धुर्यो वरदौ वायुवाहनः वासुदेवः वृद्धानुरु आदिदेवः पुरन्दरः अशोकास्तरतारणस्तारः शूरः शौरिजनेश्वरः अनुकूलशतावृतः पद्मी पद्मनिभीक्षणः पद्मनाभौ अरविन्दाक्षः पद्मगर्भः शरीरभृतः महरिद्यरिद्यौ वृद्धात्मा महाक्षौ गरुडध्वजः अतुलशर्भौ भीमः समयज्ञो हवीर्हरिः सर्वलक्षणलक्षणयो लक्ष्मीवान् समितञ्जयः विक्षरौ रोहितो मार्गौ हेतुर्दामोदरो सह महीधारो महाभागो वेगवान् अमिताशनः उद्भवः शोभनौ देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः
संस्थानः स्थानदो ध्रुवः परर्दी परं स्पष्टः अस्पष्टतुष्टः पुष्टः सुभेक्षणः रामौ विरामौ विरजौ मार्गौ नेयो नयनो अनयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्मः वैकुण्ठः पुरुषप्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुर्दोक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रभः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थाविष्टौ अभूर्धर्मयूपो महामखः नक्षत्रनेमि नक्षत्रै शमः शामः समीहनः यज्ञयुज्यो महेयज्ञ च कृतौ सत्रं सतां गतिः सर्वदक्षी विमुक्तात्मा सर्वज्ञो ज्ञान उत्तमः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृतः मनोहर जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नेकात्मा नेककर्मकृतः वत्सरौ वत्सलो वत्सै रत्नगर्भौ धनेश्वरः धर्मगुप्तकर्मधर्मी सदक्षर अक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभस्तै नेमि सत्त्वस्वः सिंहौ भूतमहेश्वरः आदिदेवो महादेवौ देवेशो देववृद्धगृहुः उत्तरौ गोपीपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभूतभोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो अमृतपः सोमः पुरुषोत्तमः विनियोजः सत्यसन्धौ दशारः सात्वतां पतिः विनियोज्यः जीवो विनीता साक्षी मृकन्दो अमितविक्रमः अम्भोनिधिरन्ततात्मा महोदधिश योऽयन्तकः अजो महारहस्यभाव्यो जितामित्रः प्रमोदनः आनन्दौ नन्दनौ नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञौ मेदिनीपतिः त्रिपददक्षिणदिशादक्षौ महाशृङ्गः कृतान्तकृतः महावराहो गोविन्दः सुषेणः कणकाङ्गदिः गुह्यो गम्भीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्गो अजितः कृष्णौ दृढसकृष्णौ अच्युतः वर्णो वारणौ वृक्षौ पुष्कराक्षौ महामनः भगवान् भगानन्दैवनमाली हलायुद्धः आदित्य ज्योतिरादित्य शैक्षिणीर्गुत अतिसत्तमः सुन्धवाखण्ड परशुरद दारुणौ द्राविणप्रदः दिवस्पृकः सर्वदृग्यो व्यासो वाचस्पतिर्योनिजः त्रिसामा सामगः सामसनिर्वाणं भेषजं भृष्व संन्यासकृत्यं शान्तौ निष्ठशान्तिपरायणमः शुभाङ्गशान्तिप्रदा सृष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवृत्तिनिवृतात्मा संकेप्ता क्षेमकृच्छिस्वः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमतांवरः श्रीधरशीष श्रीनिवासः श्रीनिधः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रशिरः स्वक्षः स्वङ्गः शतानन्दौ नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्च न संशयः उदीर्णः सर्वतचक्षुर्निशः शाश्वतः स्थिरः भूष्यो भूषणो भूतिर्विशोकः शोकनाशनः अचिर्माषण अर्चितकुम्भौ विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरतः प्रमुद्धमनौ अमितविक्रमः कालनेमि निहावीरः शौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेव कामपालः कामी कान्तः कृतागामः अनिर्देश्य वपुर्विष्णौ वीरो अनन्तौ धनञ्जयः ब्राह्मणौ ब्रह्मकृद ब्रह्मा ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणौ ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुं महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूर्यता पुण्यः पुण्यकीर्तिनामयः मनोजवस्थिरकरौ स्वसुरेता वसुप्रदः वसुप्रदौ वासुदेवः वसुरसुमनहविः सद्गति सत्कीर्ति सत्ता सद्भूति सत्यपरायणः शूरसेनो यदुश्रेष्ठौ सन्निवासः सुयामुनः भूतवासौ वासुदेवः सुरवासुनिल अनलः दर्पः दर्पदौ दृप्तौ दुर्धरौ अपातरपराजितः विश्वमूर्ति महामूर्ति दीप्तिमूर्तिर्मूर्तिमानः अनेकमूर्तिव्यक्तः शतमूर्ति शताननः एकोनेका सवाकः किं यत्तत्वद् अनुत्तमः लोकबन्धुर्लोकनाथौ माधवौ भक्तवत्सलः सुवर्णवर्णौ हेमाङ्गौ वराङ्गजनान्दी अङ्गदिः वीरः विस्मः शून्यो धृताशीरचलश्चलः अमानिमानदौ मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेधजोधन्य सत्यमेधाधराधरः तेजोवृषो धृतिधरः सर्वशस्त्रभृतांवरः प्रगृहो निगृहो विग्रहो नेकशृङ्गौ गदाग्रजः चतुर्मूर्तिश्च बाहुर्चतुर्विभुः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपात् समावर्तौ अवनिवृत्तौ आत्मा दुर्जयो दुरतिक्रमः दुर्लभौ दुर्गमौ दुर्गौ दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवसुन्दरः सुन्दौ रत्ननाभः सुलोचनः अर्कौ वाजसनः शृङ्गै जयन्तसर्वविजयी सुवर्णबिन्दुर्शोभ्यः सर्ववागीवेश्वरः
महानदौ महाग्रतौ महाभूतौ महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्ये पावनो अनिलः अमृताशो अमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुचित्तशत्रुपानः न्यवरोधो अदुम्बरौ अश्वस्थः चाणूरान्ध्रनिषून्दनः सहस्राची सप्तजिह्वाः सप्तैधा सप्तवाहनः अमूर्तिरनघौ अचिन्तयो भयकृद्भयनाशनः अणुबृहत्कृशः स्थूलो गुणभ्रनिगुणो महानः अधृतः स्वधृतः स्वायस्यः प्राङ्गवंशौ वंशवर्धनः भारभूतकथितयोगै योगीशः सर्वकामदः धनुर्धरो धनुर्वेदौ दण्डोदमहितादमः अपराजितः सर्वसहो नियन्ता अनियमो अमयः सत्त्ववानः सात्विकः सत्यसत्यधर्मपरायणः अभिप्राय प्रिया अरोअहर प्रियकृतः प्रीतिवर्धनः विहाय सगति ज्योतिर्गतिः सुरुचिः हुतभुग्विगः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तौ हुतभुग्भोक्तः सुखदौनेकजो अग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानम् अद्भुतः सनातनः सनात्मतः कपिलः कपिर्व्यः स्वस्तितः स्वस्तिकृतः स्वस्तिसप्तिभुक्तभक्षिणः आरोद्रः कुण्डलीचक्री विक्रमोर्जितशासनः शब्दातिकः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षौ दक्षिणः शमीनाम्बरः विद्युत्मो वीतभयः पुण्यश्रवणकीर्तनः उत्त्राणो दुष्कृतिः पुण्यदुःस्वप्ननाशनः वीरः रक्षणः सन्तौ जीवनः पर्यतवस्थितः अनन्तरूपो अनन्तश्री अर्जितमन्युर्भयपायः चतुश्रो गम्भीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननौ जन्मादिर्भीमौ भीमपराक्रमः आधारनिलयो अधातः पुष्पहासः प्रजाग्रः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रवणः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युर्जतातिगः भूर्वः स्वस्तर उस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत् यज्ञकृत यज्ञयज्ञभृग्यज्ञसाधनः यज्ञान्तकृतः यज्ञगुह्यं नाद अनाद च एव च आत्मयोनि स्वयं जातौ वैखानः सामगायनः देविकी नन्दनश्रेष्ठा क्षितीशः पापनाशनः शङ्खभृन्नन्दकैचक्रै शार्गगन्धवा गदाधरः रथाङ्गपाणिर्शोभ्य सर्वप्रहरारुणधः सर्वप्रहराणायुध ॐ नमः इति वनमाली गदीर्षाङ्गै शङ्खिचक्री च नन्दकै श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतौ श्रीवासुदेवाभिरक्षतौ ॐ नमः इति श्रीविष्णुसहस्रनामस्तोत्रं सम्पूर्णम्।